श्रीमद् वाल्मीकि रामायणं किष्किन्धाकाण्डं चतुर्विंशः सर्गः तारा विलाप श्रवणात् हृदयः सुग्रीवो अंगदादिभिः सीतान्वेषणं सम्प्रार्थ्य स्वस्याग्नि प्रवेशमत्तयते तेन रामोपि दुर्मना बभूव तारा रामान्तिकमेत्य भक्त्या तं प्रस्तौति जीवित त्यागोन्मुखीं तारां रामो अंगदाभ्युदयात् उदयात् उपपादनेन समाश्वासयति तामाशुवेगेन दुरासदेन त्वभिप्लुतां शोकमहार्णवेन पश्यंस्तदा बाल्यनुजस्तरस्वी भ्रातुर्वधेनात् प्रतिमेन तेपे न बाष्पूर्णेन मुखेन पश्यन् क्षणेन निर्विन्नमना मनस्वी जगाम रामस्य शनैः समीपं भृत्यैर्वृतः सम्परिद्वयमानः सतं समासाद्य गृहीत चापम् उदात माशी विषतुल्यबाणं यशस्विनं लक्षणलक्षिताङ्गम् अवस्थितं राघवमित्युवाच यथा प्रतिज्ञातमिदं नरेन्द्र कृतं त्वया दृष्टफलं च कर्म ममाद्य भोगेषु नरेन्द्र सूनो मनो निवृतं हत जीवितेन अस्यां महिष्या ृशं रुदन्त्यां पुरेति विक्रोशति दुःखतप्ते हते नृपे संशति ये संशति तेऽङ्गदे च न रामराज्ये रमते मनो मे क्रोधादर्मशादतिविप्रदर्शात् धातुर्विधो मेणुमतः पुरस्तान् हते त्विदानीं हरियूतपेऽस्मिन् सुतीक्ष्णामि विक्ष्वाकुल वरप्रतस्ये श्रेयोद्य मन्ये मम शैलमुख्ये तस्मिन् हि वासः चिरमृष्यमुखे यथा तथा वर्तयत स्ववृत्त्या नेमं निहत्य त्रिदिवस्य लाभः न त्वा जिगांसामि चरेति यन्मां मयं महात्मा मतिमानुवाच तस्यैव तद्रामवचोऽनुरूपम् इदं वचः कर्म च मेऽनुरूपम् भ्राता कथं नाम मया गुणस्य भ्रातुर्वधं राम विरोचयेत राज्यस्य दुःखस्य च वीरसारं विचिन्तयन् कामपुरस्कृतोऽपि वदोहि मे मतो नासीत् स्वमाहात् अयव्यतिकाक्रमान् ममासीत् बुद्धिरन्दौरात् दौराभ्यात् प्राणाहारी व्यतिक्रमः द्रुमशाकवभग्नोऽहं मुहूर्तं परिनिष्ठनं सान्त्वयित्वा त्वनेनोक्तो न पुनः कर्तुमर्हसि भ्रातृत्वा मार्यभावश्च धर्मशानेन रक्षितः मया क्रोधश्च कामश्च कपित्वं च प्रदर्शितम् अचिन्तनीय परिवर्जनीय मविश्वसनीयं स्वनवेक्षणीयं प्राप्तोऽस्मि पाप्मानमिदं वयस्य भ्रातुर्वदात्वाष्ट्र वदा दिवेन्द्रः पाप्मानमिन्द्रस्य मयी जलं च वृक्षाश्च कामं जुगृह स्त्रियश्च को नाम पाप्मानमिमं सहेत शाकामृगस्य प्रतिपत्तुमिच्छेत् नार्हामि सम्मानमिमं प्रजानां न यौवराज्यं कुत एव राज्यम् अधर्मयुक्तं कुलनाशयुक्तम् एवं विधं राघव कर्म कृत्वा पापस्य कर्तास्मि निहार्हिक विगार्हिकस्य क्षुद्रस्य लोकापकृतस्य लोके शोको महान् मामभिवर्ततेयम्
वृष्टेर्यथा विम्नमि वाम्बुवे वेगः सादर्यगाता परगात्र बालः संतापहस्ताक्षि शिरो विशानः एनो मयो माम विहन्ति हस्ति दृप्तो नदी कूलमिव प्रवृद्धः अम्भो शतेदं नृवरावि शह्यं निवर्तते मे हृदि साधुवृत्तम् अग्नौ विवर्णं परितप्यमानं किट्टं यथा राघवजातरूपं महाबलानां हरियूतपानां इदं कुलं राघवमन्निमित्तम् अस्यांगदस्यापि च शोकतापात् ददास्तितप्राणमितीव मन्ये सुतस्तु लभ्य सुजनस्तु वश्यः कुतस्तु पुत्र सदृशोऽङ्गदेन न चापि विद्येत स वीरदीशो यस्मिन् भवेत् सोदरसन्निकर्षः उद्याङ्गदो वीरवरो न जीवित् जीवेत माता परिपालनार्थं विना तु पुत्रं परितापदीना सा नैव जीवेदिति निश्चितं मे सोऽहं प्रवेक्ष्याभ्य यतिदीप्तमग्निं भ्रात्रा च पुत्रेण च सख्यामिच्छन् इमे विचेष्यन्ति हरिप्रवीरा सीतां निदेशे परिवर्तमानाः कृत्स्नं तु ते सेत्स्यति कार्यमेतन् मप्यप्यपतीते मनुजेन्द्रुपुत्र कुलस्य हन्तारमजीवनार्हं रामानुजानीहि कृतागसं ताम् इत्येवमार्तस्य रघुप्रवीरः श्रुत्वा वचो वालिजगन् यजस्य संजात बाष्पः परवीरहन्ता रामो मुहूर्तं विमना बभूव तस्मिन् क्षणे भीक्षणमवेक्षमानः क्षितिं क्षमावान् भुवनस्य गोप्ता रामो रुदन्तीं व्यसने निमग्नां समुत्सुकः सोत ददर्श तारां तां चारुनेत्रां कपिसिंहनाथां पतिं समाश्लिष्य तदा शयानाम् उत्तापयामासुरदीनसत्त्वां मन्त्रिप्रदाना कपिराजपत्नीं सा विस्फुरन्ती परिरभ्यमाना भर्तुः समीपाद पनीयमाना ददर्श रामं शरचापपाणिं स्वतेजसा सूर्यमिव ज्वलन्तं सुसंवृतं पार्थिवलक्ष्मणैश्च तं चारुनेत्रं मृगशावनेत्रा अदृष्टपूर्वं पुरुषप्रदानम् अयं स काकुत्स्थ इति प्रजज्ञे तस्येन्द्रकल्पस्य दुरासदस्य महानुभावस्य समीपमार्य आर्तातितूर्णं व्यसनं प्रपन्ना जगामतारा परिविह्वलन्ती तं सा समासाद्य विशुद्धसत्त्वं शोकेन सम्भ्रान्तशरीरभावा मनस्विनी वाक्यमुवाच तारा रामं रणोत्कर्षन लब्धलक्ष्यं त्वमप्रमेयश्च दुरासदश्च जितेन्द्रियश्चोत्तमधर्मकश्च अक्षीणकीर्तिश्च विचक्षणश्च क्षितिक्षमावान् क्षतयोजोपमाक्षः त्वमात्तबाणासनबाणपाणिर्महाबलसंहननोपपन्नः मनुष्यदेहाभ्युदयं विहाय दिव्येन देहाभ्युदयेन युक्तः येनैव बाणेन हतप्रियो मे तेनैव बाणेन हि मां जहीहि हता गमिष्यामि समीपयस्य न मां विना वीररमेव वाली स्वर्गेऽपि पद्मामलपत्रनेत्र समेत्य सम्प्रेक्ष्य च मामपश्यन् न ह्येष उच्चावचताम्रचूडा विचित्रवेषाप्सरसो भाषि
भजिष्यत् सर्गेऽपि शोकं च विवर्णतां च मया विना प्राप्स्यति वीरवाली रम्ये नरेन्द्रस्य तटावकाशे विदेह कन्यारहितो यथा त्वं वेत्त तावद्वनिता विहीनः प्राप्नोति दुःखं पुरुषः कुमारः तत्त्वं प्रजानज्जहि मां न बाली दुःखं ममादर्शनजं भजेत यच्चापि मन्येत भवान् महात्मा श्रीघातदोषस्तु भवेन्न मह्यम् आत्मेयमस्येति हि मां जहि त्वं न स्त्रीवदस्यान्मनुजेन्द्रपुत्र शास्त्रप्रयोगाद्विविदाश वेदात् अनन्यरूपा पुरुषस्य दाराः दारप्रदानाद्दिनदानमन्यत् प्रदृश्यते ज्ञानवतां हि लोके त्वं चापि मां तस्य मम प्रियस्य प्रदास्यसे धर्ममवेक्ष्य वीर अनेन दानेन न लप्स्यसे त्वमधर्मयोगं मम वीरगातात् आतार्मणामपनीयमानाम् एवं गतां नार्हसि मामहन्तुम् अहं हि मातङ्ग विलासगामिना प्लवङ्गमाना मृषमेण धीमता विना वरोर्होत्तमहेममालिना चिरं न शक्ष्यामि नरेन्द्र जीवितुम् इत्येवमुक्तस्तु विभुर्महात्मा तारां समाश्वास्य हितं बभाषे मा वीरभार्ये विमतिं कुरुष्व लोको हि सर्वो विहितो विधात्रा तं चैव सर्वं सुखदुःखयोगं लोको ब्रवीतेन कृतं विधात्रा त्रयोऽपि लोको लोका विहितं विधानं नातिक्रमन्ते वशगाहितस्य प्रीतिं परां प्राप्स्यसि तां तथैव पुत्रश्च ते प्राप्स्यति यौवराज्यम् छात्राविधानं विहितं तथैव न शूरपत्न्यः परिदेवयन्ति आश्वासिता तेन महात्मना तु प्रभावयुक्तेन परन्तपेन सा वीरपत्नी ध्वनता स्मुखेन सुवेशरूपा विररामतारा इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे चतुर्विंशः सर्गः।